मित्रों, ये जो मैं पाठ करने जा रहा हूं, इस मंत्र को गणेश स्तोत्रम कहते हैं। इस मंत्र को सुनने मात्र से ही दुख, तकलीफ और आपके शरीर से सारी तकलीफें दूर हो जाती हैं और आपको और आपके घर वालों को बहुत सारी खुशियां मिलती हैं। सुख, समृद्धि, यश, वैभव की प्राप्ति होती है। तो चलिए, मैं गणेश स्तोत्रम का पाठ करता हूं और आप ध्यान से सुनिए। और हां भक्तजनों, मेरे आने वाले मंत्रों को सुनने के लिए सबसे पहले हमारे चैनल को सब्सक्राइब कर लीजिए। जय श्री गणेश। संकष्टनाशन गणेश स्तोत्रम। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेश स्तोत्रम संपूर्णम्। ओम गणपतये नमः। ओम श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थ सिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि
त्रिसन्ध्यं जः पठे नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं जः पठे नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्
द्वादशैतानि नामानि त्रिसन्ध्यं जः पठे नरः न च विघ्नमयं तस्य सर्वसी सिद्धकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं जः पठे नरः न च विघ्नमयं तस्य सर्वसी सिद्धकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं
द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च
दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम्
नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थीं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थीं लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकम् भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च
धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च
खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्या मायुः कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च खष्टं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं जः पठेन्नरः न च विघ्नमयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थिं लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेद गणपतिस्तोत्रं खड्भिर्माशैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टानां ब्राह्मणानां च लिखित्वा जः समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्री नारदपुराणे संकष्टनाशन गणेशस्तोत्रं सम्पूर्णम्। ॐ गणपतये नमः। ॐ श्री गणेशाय नमः।